तन्मयादितरतश्च तेने ब्रह्महृदाय आदिकवे मुह्यन्त्यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्तत् सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्यकृतिभिः शुश्रूषभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः अत एव उच्यते तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् यस्मात् भगवता एषः एव उक्तः सः तस्मात् स एव श्रोतव्यादिः भगवान् व्यासः हरिमेव भागवते अवर्णयत् अतः तमेव हरिं श्रवणादिभिः भजनीयः स एव हरिः तदेव उच्यते पिबन्ति तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यो कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवत आत्मनः सतां कथामृतं श्रवणपुटेषु संवृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरहान्तिकम् अतएव उच्यते इदानीम् उपसंहारः क्रियते द्वितीयस्कन्धे द्वितीय अध्यायस्य उपसंहारः अतः पिबन्ति ये भगवतः आत्मनः सतां सतां सकाशात् इत्यर्थः सतां सकाशात् ये आत्मनः भगवतः कथामृतं श्रवणपुटेषु संवृतं पिबन्ति श्रवणपुटेषु संवृतम् अर्थात् संपूरितम् अर्थात् श्रवणद्वारा भागवत कथामृतं ये पिबन्ति इत्यर्थः अतः भागवत कथामृतं ये पिबन्ति पुनन्ति ते विषय विदूषित आशयं पुनन्ति विषय विदूषितं विषयैः विशेषेण दूषितं विदूषितं विषय पदार्थैः विशेषेण दूषितं भवति अस्माकं मनः तच्चरण सरोरुहान्तिकं व्रजन्ति ते पुनन्ति अतः विषय विदूषित मनाः वयं यदि भागवतामृतस्य पानं क्रियते तर्हि अस्माकं मनसि ये दोषाः सन्ति तेषां दोषाणां परिमार्जनं भवति अनन्तरं व्रजन्ति तच्चरण सरोरुहान्तिकम् निर्गतदोषाः मृष्टदोषाः विमृष्टदोषाः जनाः भगवतः चरणारविन्दम् आश्रयन्ति इति उच्यते अतः पिबन्ति ये भागवत रसामृतं भगवतः आत्मनः सताम् इति हरिश्रवणस्य इत्थं भावं दर्शयन् फलमपि वदन्ति इदानीम् आत्मनः आदानादिकर्ता भवति भगवान् एव आदानादिकर्तुः सतां सकाशात् श्रवणपुटेषु संवृतम् इत्यस्य सम्यक् पूरितम् अथवा संवृतम् इत्यस्य सद्भ्यः श्रद्धया श्रुतम् इत्यर्थः विषय विदूषित आशयं विषय पदार्थैः विशेषेण रूपेण मलिनीकृत अंतःकरणम् आशयं नाम अंतःकरणं मलिनीकृत अंतःकरणं तत् पुनन्ति शोधयन्ति ते पुनन्ति कथं पुनन्ति शोधयन्ति कथं शोधयन्ति भागवतामृत पानेन कलुषितं यन्मनः वर्तते तन्मनः शोधयन्ति पुनन्ति अनन्तरं व्रजन्ति तच्चरण सरोरुहान्तिकं ते अनन्तरं व्रजन्ति इति उक्तम् अथ तृतीयोऽध्यायः श्रीशुक उवाच
एवमेतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणाम्। इदानीं शुकः परीक्षित् राजानमुद्दिश्य एतद्वदति। परीक्षितं राजानम् उद्दिश्य शुकः ब्रूहि यद्वा विपर्ययम् इति प्रश्नोत्तरं वक्तुं यच्छ्रोतव्यम् इति प्रश्नोत्तरकथनं तावदुपसंहरति। एवमेतत् इति एवमेतत् निगदितं पृष्टवान् यत् भवान् मम मां प्रति यं प्रश्नं भवान् कृतवान् यं प्रश्नं कृतवान् अस्ति भवान् तस्य प्रश्नस्य उत्तरं मया निगदितम्। अर्थात् मनुष्यस्य मरणात् पूर्वं किं कर्तव्यम्, अन्तिमक्षणे अस्माभिः किं करणीयम् इति परीक्षित् राजः सः राजा भवति। परीक्षित् राजः अन्तिमक्षणे किं कर्तव्यम् इति पृष्टवान्। तस्य उत्तररूपेण एतदुक्तं निगदितं। किं निगदितम्? अन्त्यकाले अस्माभिः भागवतस्य श्रवणं करणीयम् इति उक्तम्। नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणाम्। भवान् मम मां यत् पृष्टवान् इति यदुक्तं, मनुष्येषु मध्ये ये मनीषिणः, मनुष्येषु मध्ये ये बुद्धिमन्तः वर्तन्ते, ये म्रियमाणाः, इदानीं मरणसमीपं ये गताः सन्ति, तेषां नृणां यत् कर्तव्यं, किं कर्तव्यम् इति भवान् यत् पृष्टवान्, एतस्य उत्तरमेव पूर्वोक्तप्रकारेण मया कथितं निगदितं। ब्रह्मवर्चसकामस्तु यदेत ब्रह्मणस्पतिम् इन्द्रियम् इन्द्रियकामस्तु प्रजाकामः प्रजापतीन्। इदानीं ब्रूहि यद्वा विपर्ययम् इति यन्मुमुक्षुणा मोक्षविरोधि त्याज्यं तुच्छफलकं श्रोतव्यादिकं राज्ञा पृष्टं तद्दर्शयति। मुमुक्षुणां मोक्षविरोधि किं त्याज्यम् अस्माभिः इत्यपि पृष्टं। यद् श्रोतव्यं यत् कर्तव्यं मरणकाले सन्निहिते सति, यत् कर्तव्यं यत् श्रोतव्यं यदाचरणीयं तत्सर्वं वद इति उक्तवान्। अनन्तरं पुनः किं पृष्टवान्? यन्न कर्तव्यं तदपि वदतु इत्यपि पृष्टवान्। तदेव उच्यते इदानीं राज्ञा पृष्टं दर्शयति। तुच्छफलकं श्रोतव्यादिकं राज्ञा यत् पृष्टं तद्दर्शयति। ब्रह्मवर्चसकामस्तु यदेत ब्रह्मणस्पतिं। ब्रह्मवर्चसकामः स्तु अर्थात् वेदाध्ययनादि जनित वर्चः। वर्चः नाम विशेष कामः, विशेष इच्छा। वेदाध्ययनानन्तरं तेन वेदाध्ययनेन या विशेष इच्छा अस्माकं मनसि समुदेति तादृश विशेष कामः एव विशेषवर्चः इत्युच्यते। ब्रह्मवर्चः ब्रह्मवर्चकामस्तु तादृश विशेष इच्छावान् पुरुषः भवति। ब्रह्मणस्पतिं वेदपतिं वायुं यजेत। वेदाध्ययनानन्तरं मन्मनसि या विशेष इच्छा वर्तते ताम् इच्छां पूरयतु इति यदि तस्य मनसि इच्छा, तस्याः इच्छायाः फलं मम भवेत् इति सः चिन्तयति, तर्हि ब्रह्मणस्पतिं वायुं यजेत। ब्रह्मणस्पतिं नाम वेदपतिम् इत्यर्थः। ब्रह्मशब्दस्य वेद इत्यर्थः। ब्रह्मणस्पतिं वेदपतिं, वेदपतिः कः? वायुः। वेदपतिं वायुं यजेत। ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम्। इंद्रियम् इन्द्रियकामस्तु इन्द्रियकामस्तु तत्तत् तन्त्रोक्त द्रव्यैः वायुं यजेत।
इदञ्च वक्ष्यमाणं सर्वत्रापि अस्माकं सम्पद्यते एवम् इन्द्रियकामः अर्थात् चक्षुरादि इन्द्रियाणि अस्माकं सन्त्येव इन्द्रियकामः इत्यस्य अर्थः कः अर्थात् इन्द्रियपाटवकामः इत्यर्थः इन्द्रियेषु अत्यधिकं पटुत्वं भवेत् इति यः इच्छति सः इन्द्रियपाटवकामः अर्थात् इन्द्रियकामस्तु इन्द्रियं यजेत इन्द्रियाधिपतिं यजेत इत्यर्थः प्रजाकामः प्रजाः भवेयुः इति यदि मनसि इच्छा भवति सः प्रजाकामः भवति अर्थात् पुत्रकामः प्रजापतीन् यजेत प्रजापतयः के दक्षादयः तान् यजेत इत्यर्थः एवं क्रमेण ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणः पतिम् ब्रह्मणः इन्द्रियम् इन्द्रियकामस्तु प्रजाकामः प्रजापतीन् इति उक्तम् एवञ्च इदानीं किमुक्तं भवति मुमुक्षुः मुमुक्षुणा किमाचरितव्यं किं श्रोतव्यम् इत्यस्य अन्त्यकाले पुनः भागवतस्य श्रवणं भवेत् इति उक्तम् अनन्तरं कस्य श्रवणं न भवेत् किं न कुर्यात् इति आलोच्य अज्ञाः जनाः किं सेवन्ते इत्येतत् सर्वम् इदानीं यत् पृष्टमासीत् तस्य उत्तरं शुकमुनिः इदानीं वदति अनन्तरं ब्रह्मवर्चसकामस्तु यरेत ब्रह्मणस्पतिम् इन्द्रियमिन्द्रियकामस्तु प्रजाकामः प्रजापतीन् देवीं मायान्तु श्रीकामः तेजस्कामः विभावसुम् वसुकामो वसून् रुद्रान् वीर्यकामस्तु वीर्यवान् इति एतदुच्यते इदानीम् अनन्तरं किमुच्यते मायान्तु देवी मायान्तु श्रीकामः देवीं मायाम् अर्थात् मायाम् इत्यस्य लक्ष्मीः इत्यर्थः देवीं लक्ष्मीं पुनः श्रीकामः यस्य ऐश्वर्यस्य आर्जने इच्छा भवति सः ऐश्वर्यकामः भवति सः लक्ष्मीं देवीं सः भजतु मायां देवीं तु श्रीकामः तेजस्कामः विभावसुम् तेजस्कामः अर्थात् मम शरीरस्य विशेषरूपेण कान्तिः भवेत् इति यदि यस्य मनसि इच्छा भवति सः कस्य पूजां कस्य भजनं करणीयम् इति चेत् तदुच्यते तेजस्कामः शरीरकान्तिकामः विभावसुम् विभावसुः अग्निः अग्नेः आराधनं कर्तव्यम् अनन्तरं वसुकामः अर्थात् धनकामः विशेषरूपेण द्रव्यादि धनकामः वसुकामः वसून् अष्टवसवः सन्ति किल तान् वसून् भजेत रुद्रान् वीर्यकामस्तु वीर्यदान् वीर्यदान् रुद्रान् वीर्यं दास्यन्ति के रुद्राः एकादश रुद्राः सन्ति एकादश रुद्राणां सेवनं करणीयं तपः करणीयं पूजनं भवेत् पूजां कुर्यात् किमर्थं वीर्यकामस्तु मम वीर्यं भवेत् शौर्यं भवेत् इति यदि मनसि इच्छा भवति सः वीर्यकामः भवति सः वीर्यकामः पुरुषः वीर्यदान् एकादश रुद्रान् भजेत यजेत इत्यन्वयः अन्नाद्यकामस्तु अदितिं स्वर्गकामो अदिते सुतान् विश्वान् देवान् राष्ट्रकामः साध्यान् संसाधको विशाम् इत्येतत् सर्वमपि उच्यते अनन्तरम् अन्नाद्यकामः अन्नाद्यं नाम भोज्यं
अन्नं नाम भोज्यम्, अद्यं नाम भक्ष्यम्, एवञ्च अन्नाद्यकामः मम अन्नं भवेत्, भक्ष्यादिकं भवेत् प्रतिदिनं भोजनार्थम् इति यदि मनसि इच्छा भवति तर्हि सः अन्नाद्यकामः भवति। अन्नाद्यकामस्तु अदितिम्, अदितिः वर्तते, अदितिं स्मरेत, अदितिं यजेत। स्वर्गकामः अदिते सुतान्, अदितेः सुताः भवन्ति आदितेयाः अर्थात देवाः अथवा सुतान् आदित्यान् इत्यर्थः। अदितेः अपत्यं पुमान् आदित्यः, द्वादश आदित्याः वर्तन्ते किल, अतः द्वादश आदित्यान् स्वर्गकामः आदित्यान् यजेत। विश्वान् देवान् राष्ट्रकामः विशां देशस्थप्रजानां संसाधकः इति। तत्र विश्व राष्ट्रकामः राष्ट्रं भवेत्, राष्ट्र अधिपतिः अहं भवेयम् इति यदि इच्छा वर्तते तर्हि विश्वान् देवान् यजेत। साध्यान् संसाधको विशाम् इति वर्तते। विशाम् इत्यस्य देशे प्रजाः सन्ति किल, देशस्थप्रजानां संसाधकः साध्यान्, संसाधकः सः कान् यजेत, साध्यान् यजेत। स्वाधीनतां, संसाधकः इत्यस्य अर्थः कः? अस्मिन् देशे याः प्रजाः सन्ति ताः प्रजाः मम वशे समागच्छेयुः इति यदि इच्छा भवति तर्हि सः साध्यान् यजेत। साध्याः इति देवताः प्रभेदः भवति, तान् साध्यान् यजेत इति उच्यते। अनन्तरम् आयुष्कामो अश्विनो देवो, विशेषरूपेण मम आयुः भवेत् इति यदि इच्छा भवति तर्हि आयुष्कामः अश्विनौ देवौ वर्तेते, अश्विनौ देवौ वर्तेते, तौ देवौ यजेत इति उच्यते। अनन्तरम् आयुष्कामो अश्विनौ देवौ पुष्टिकामो इलां व्रजेत्। इलां नाम भूमिः इत्यर्थः, भूमिं भूदेवीं यजेत इत्यर्थः। पुष्टिकामः देहपुष्टिं कामयति यः सः पुष्टिकामः। सः पुष्टिकामः किं सः इलां भूदेवीं यजेत। प्रतिष्ठाकामः इत्यस्य स्वस्थानात् अप्रच्युतिकामः इत्यर्थः। मम स्थानभ्रंशता न भवेत् इति यः इच्छति, सर्वदा मम यस्मिन् स्थाने इदानीम् अहमस्मि, मुख्यमन्त्रिस्थाने वा राजस्थाने मन्त्रिस्थाने वा यदि अहम् इदानीं यदि सः भवति तर्हि तस्मात् स्थानात् प्रच्युतिः मम न भवेत् इति यस्य मनसि इच्छा वर्तते सः प्रतिष्ठाकामः भवति। सः प्रतिष्ठाकामः स्वस्थानात् अप्रच्युतिकामः इत्यर्थः। पुष्टिकामः इलां व्यजेत, प्रतिष्ठाकामः पुरुषः रोदसी लोकमातरौ, रोदसी इत्यस्य द्यावापृथिव्यौ इत्यर्थः। लोकमातरौ लोकस्य मातापितरौ, द्यावापृथिव्यौ पृथिवी माता, द्यौः पिता, पृथिवी माता भवति, द्यौः पिता भवति, एवञ्च द्यावापृथिव्यौ यजेत इत्यर्थः। यतः श्रुतिः एवं वर्तते। श्रुतौ किम् उच्यते? मदुद्यौरस्तु नः पिता इति वर्तते। मदुद्यौरस्तु नः पिता, नः पिता द्यौः इति उक्तम्।
अतः द्यौः पिता भवति, पृथिवी पुनः माता भवति। एवञ्च मातापितरौ यजेत इत्यर्थः। प्रपञ्च द्यावापृथिव्यौ लोकस्य मातापितरौ वर्तेते, तत्र तौ यजेत इति उक्तम्। रूपाभिकामः गन्धर्वान् स्त्रीकामो अप्सर उर्वशीम् इत्युच्यते। रूपाभिकामः मम अत्यन्तं रूपं भवेत्, सौन्दर्यम् अपेक्षितं चेत् तर्हि गन्धर्वान् यजेत इति उच्यते। गन्धर्वान् उद्दिश्य यागं कुर्यात् इत्यर्थः। अनन्तरं अप्सराश्चासौ उर्वशी च इति अप्सर उर्वशी इति वर्तते। गन्धर्वान् स्त्रीकामः अप्सर उर्वशीम् इति वर्तते। अप्सरा अप्सरा च सा अथवा अप्सराश्च असौ उर्वशी च अप्सर उर्वशी। अप्सर उर्वशी या वर्तते ताम् ऊर्वशीं यजेत, कः स्त्रीकामः इति उक्तम्। आधिपत्यकामः सर्वेषाम् आधिपत्यकामः परमेष्टिनं यजेत। परमेष्टिनं नाम चतुर्मुखः। चतुर्मुखः परमेष्टि इत्युच्यते। परमेष्टि पितामहः इति। अतः चतुर्मुखब्रह्मा भवति परमेष्टि। एवञ्च चतुर्मुखब्रह्माणं यजेत, कः सर्वेषाम् आधिपत्यकामः। अहं सर्वेषाम् अधिपतिः भवेयम्, अधिपतिः अहं भवेत् इति यदि इच्छा भवति, सर्वेषाम् आधिपत्यकामः चतुर्मुखब्रह्माणं यजेत इत्यर्थः। अनन्तरं यज्ञं यजेत यशस्कामः। यशस्कामः यज्ञं व्रजेत। यजेत इत्यस्य यज्ञं कुर्यात् इत्यर्थः। यज्ञम् इदानीं यज्ञं यजेत इति वर्तते किल, अस्य अर्थः अत्र यज्ञशब्दस्य इन्द्रः इत्यर्थः। एवञ्च यशस्कामः मम कीर्तिः भवेत् इति यदि इच्छा भवति तर्हि कीर्तिकामः पुरुषः इन्द्रं यजेत, अर्थात् इन्द्रमुद्दिश्य यागं कुर्यात् इत्यर्थः। फलभेदात् अत्र पुनरुक्तिः न इति अस्माभिः ज्ञातव्यम्। यदि द्विवारम् उच्यते तर्हि फलभेदात् तत्र पुनरुक्तिः न भवति इति अस्माभिः ज्ञातव्यम्। अतः कोशकामः प्रचेतसम्। कोशकामः पुरुषः यज्ञाभिमानी भवति इन्द्रः, अतः इन्द्रं यजेत इत्यर्थः। अथवा इन्द्रसूनुः वर्तते, जयन्तः भवति, जयन्तं यजेत इत्यर्थः। कोशकामः, कोशः वसुः सञ्चयः, कोशः वसूनां सञ्चयः कोशः इत्युच्यते। तत्र निधिः इत्यर्थः। निधिकामः पुरुषः प्रचेतसं वरुणं यजेत इति उक्तम्। प्रचेता वरुणः पाशी यादसां पतिरः पतिः इति अमरः। विद्याकामस्तु विद्यां यः इच्छति सः विद्याकामस्तु गिरिशं। गिरिशं नाम दक्षिणामूर्तिधरं, दक्षिणामूर्तिं यजेत इत्यर्थः। अनन्तरं पुनः प्रदेशं गिरिशं दक्षिणामूर्तिधरं यजेत। दाम्पत्यार्थे पुनः अखण्डित दाम्पत्यं मम भवेत् अथवा अखण्डित दाम्पत्याय पुनः विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीम् इति वर्तते। अखण्डित दाम्पत्यं भवेत् इति यदि मनसि इच्छा भवति, सः अखण्डित दाम्पत्यकामः भवति। सः पुनः उमां सतीम्,
ಉಮಾದೇವೀಂ ಯಜೇತ ಇತ್ಯರ್ಥ. ಧರ್ಮಾರ್ಥಂ ಉತ್ತಮ ಶ್ಲೋಕಂ ತಂತುಂ ತನ್ವನ್ ಪಿತॄನ್ ಯಜೇತ್ ರಕ್ಷಾಕಾಮಃ ಪುಣ್ಯಜನಾನ್ ಓಜಸ್ಕಾಮೋ ಮರುದ್ಗಣಾನ್ ಇತ್ಯೇತದ್ ಏತತ್ ಸರ್ವಂ ಸ್ಪಷ್ಟಂ ವರ್ತತೆ. ಅತಃ ಉಚ್ಯತೆ ಅತ್ರ ಧರ್ಮ ಅರ್ಥ ಅನಂತರಂ ಕಿಂ ಉಕ್ತಂ ಇದಾನಿಂ ಯಜ್ಞಂ ಯಜೇತ್ ಯಶಸ್ಕಾಮಃ ಕೋಶಕಾಮಃ ಪ್ರಚೇತಸಂ ವಿದ್ಯಾಕಾಮಸ್ತು ಗಿರಿಶಂ ದಾಂಪತ್ಯಾರ್ಥಂ ಉಮಾಂ ಸತೀಂ ಧರ್ಮಾರ್ಥಂ ಉತ್ತಮ ಶ್ಲೋಕಂ. ಧರ್ಮಾರ್ಥಂ ನಾಮ ಇಷ್ಟಾಪೂರ್ತಾದಿ ಪ್ರವೃತ್ತ ಧರ್ಮಲಬ್ಧ್ಯರ್ಥಂ ಅರ್ಥಾತ್ ಪುಣ್ಯ ಸಂಪಾದನಾರ್ಥಂ ಕಿಂ ಕರಣೀಯಂ ಇತಿ ಚೇತ್ ಉತ್ತಮ ಶ್ಲೋಕಂ. ಉತ್ತಮ ಶ್ಲೋಕಂ ಧರ್ಮ ವಿಷಯ ಉತ್ತಮೈಃ ಶ್ಲೋಕ್ಯತೆ. ಉತ್ತಮೈಃ ಶ್ಲೋಕ್ಯತೆ ಕಃ ಯಮಃ. ಅತಃ ಧರ್ಮಸ್ಯ ಧರ್ಮಂ ಯಜೇತ ಇತ್ಯರ್ಥ. ಉತ್ತಮ ಶ್ಲೋಕಂ ಧರ್ಮಂ ಯಜೇತ. ತಂತುಂ ತನ್ವನ್ ಪಿತॄನ್ ಯಜೇತ್ ಇತಿ ವರ್ತತೆ. ತಂತುಂ ತನ್ವನ್ ಇತ್ಯಸ್ಯ ಅರ್ಥಃ ಕಃ? ತಂತುಂ ನಾಮ मम संतानाभिवृद्धिः भवेत् इति मम मनसि इच्छा भवति यदि तर्हि सः तन्तुकामः प्रजातन्तुं मा व्यवच्छेत्सीः इति वर्तते. अतः तन्तुकामः इत्यस्य सन्ततिकामः संतान अभिवृद्धिकामः पुरुषः तन्वन् इति वर्तते. तन्वन् नाम कुर्वन् इत्यर्थः. तन्तु तन्वन् पितॄन् यजेत् सः संतानाभिवृद्धिं तन्वन् कुर्वन् इच्छन् सः पितॄन् यजेत् इत्यर्थः. अनन्तरं रक्षाकामः पुण्यजनान् इति वर्तते. पुण्यजनान् नाम यक्षान् इत्यर्थः. मणिभद्रादयः यक्षाः इति उक्तम्. अतः मणिभद्रादीन् यक्षान् यजेत् रक्षाकामः. रक्षणं भवेत् सर्वदा मम रक्षणं भवेत् इति यदि इच्छति सः पुण्य. ओजस्कामः मरुद्गणान्. ओजः नाम बलं. बलकामः पुरुषः मम अतीव बलं भवेत् देहे इति यदि इच्छति तर्हि ओजस्कामः मरुद्गणान्. 59 मरुदः वर्तन्ते. तादृश मरुद्गणान् सेवेत यजेत. वदतु. पुण्यजनाः इति पुनः वदतु के भवन्ति? पुण्यजनाः तत्र यातुदानः पुण्यजनः इति अमरकोशे वर्तते. राक्षसप्रभेदः. पुण्यजनः इत्यस्य पुण्यं ये कुर्वन्ति जनाः ते पुण्यजनाः इति नार्थः संस्कृतभाषायां. पुण्यजनाः नाम राक्षसाः इत्यर्थः. ज्ञातं वा? पुण्यजनाः इत्यस्य राक्षसाः इत्यर्थः. यातुदानः पुण्यजनः इति अमरकोशे वर्तते. अतः राक्षसप्रभेदः यातुदानः. अतः पुण्यजनान् नाम यक्षान्. यक्षाः रक्षाः इति वर्धन्ते. अतः देवता प्रभेदे भवन्ति यक्षाः इति. ते पुण्यजनाः इति उक्ताः. अतः पुण्यजनान् यक्षान् इत्यर्थः. यद्यपि यक्षान् राक्षसाः इति नार्थः, यक्षान् इत्यर्थः. मणिभद्रादयः यक्षाः इति वर्तन्ते. तान् सेवेत, तान् यजेत इत्यर्थः. धर्मार्थम उत्तम श्लोकम तंतुम तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनान् ओजस्कामो मरुद्गणान् राज्यकामो मुनून् देवान् निरुतीन् तु अभिचरन् यजेत् ग्रामकामः यजेत् सोमम् अकामः पुरुषं पुमान्. अभिचरन् राज्यकामः मुनून् देवान्. मनवः वर्तन्ते किल. तादृश मुनून् देवान् स्वयंभुवादवः मनवः वर्तन्ते.
तान् मनून् यजेत राज्यकामः इति उक्तम्। निवृत्तीन् अभिचरन् यजेत। अभिचरन् नाम किम्? अभिचारः इति इत्यस्य अर्थः कः? शत्रुमरणोद्देशेन कृतः यागः अभिचारयागः इति उच्यते। शत्रोः मरणं भवेत् इति दृष्ट्या यदि यागः क्रियते, यत्किञ्चित् कर्म क्रियते तत् कर्म अभिचार कर्म इति उच्यते। अतः अभिचरन् इत्यस्य अर्थः कः? शत्रुमरणम् इच्छन् यदि शत्रोः मरणं भवेत् इति यदि तस्य मनसि इच्छा वर्तते, शत्रुमरणकामः, निवृत्तीन्, निवृत्तयः इति वर्तन्ते देवतागणमध्ये। कोणादि दिक्पतिः सः निवृत्तिः इति दिक्पतिः, कोणाधिपतिः, तं यजेत् इत्यर्थः। ग्रामकामः यजेत् सोमं। ग्रामकामः मम एकः ग्रामः मदधीनो भवेत् इति यदि इच्छा भवति तर्हि सः सोमं यजेत। सोमं नाम चन्द्रं, चन्द्रम् उद्दिश्य यागं कुर्यात् इत्यर्थः। अस्माकं पुस्तके लिखितं कामकामः यजेत् सोमम्। अकामः पुरुषं पुमान्, सोमम् अकामः पुरुषं पुमान्। अकामः पुरुषं पुमान् नाम पुरुषं नाम ब्रह्माणं रुद्रं वा तथा च उक्त अन्य मोक्ष विरोधी सर्वजयादि कामः इत्यर्थः। अत्र नन्य वर्तते, अकामः इति वर्तते। अकामः इत्यस्य अर्थः कः? न कामः अकामः। अत्र नन्य वर्तते। ननः अर्थः कः? अन्यार्थकः, भेदार्थकः अत्र। अतः विरुद्धार्थत्वं च विवक्षितम्। एवञ्च अन्यार्थत्वं विरुद्धार्थत्वं च अत्र विवक्षितम्। अतः तथा च अन्य मोक्ष विरोधी सर्वजयादि कामः इत्यर्थः। पुरुषं नाम ब्रह्माणं रुद्रं वा यजेत इत्यर्थः। अतः अत्र पुरुषशब्दस्य अत्र विष्णुः इति नार्थः। पुरुषं नाम ब्रह्माणं रुद्रं वा इत्यर्थः। एवं सर्वम् उक्तं। राज्यकामो मनून् देवान् निरतीन् त्वभिचरन् यजेत्। ग्रामकामो यजेत् सोमम्। अकामः पुरुषं पुमान्। अकामः सर्वकामो वा मोक्षकामो उदारधीः। अकामः इत्यस्य धर्मकामः वा मोक्षकामोऽपि यः भवेत् अथवा सर्वकामः यः सः विष्णुं पुरुषं यजेत् इति स्कान्दे वर्तते। अकामः तत्र यजेत् सोमम् अकामः पुरुषं पुमान् इत्यत्र अन्यः अर्थः। अकामः सर्वकामो वा इत्यत्र अन्यः अर्थः। अतः अकामः धर्मकामो वा, सर्वकाम इत्यस्य धर्मकामो वा मोक्षकामोऽपि यो भवेत्, मोक्षकामः भवेत्, उदारधीः यः भवेत्, अथवा सर्वकामः तीव्रेण भक्तियोगेन यजेत पुरुषं हरिं। यदि सर्वम् इच्छति, एतत् जगति यद्यद्वर्तते तत् सर्वम् इच्छति, अनन्तरं मोक्षमपि इच्छति, भगवद्भक्तिमपि इच्छति, तर्हि किं करणीयम् इति चेत् साक्षात् विष्णुं यजेत। तदेव तीव्रेण भक्तियोगेन यजेत पुरुषं परं पुरुषं विष्णुं यजेत्। कथं यजेत् इत्यस्य भक्तियोगेन यजेत्। यदि विष्णौ भक्तिः क्रियते तर्हि सर्वमपि अस्माकम् अस्मिन् लोकेऽपि सर्वं भवति, अनन्तरं स्वर्गादिफलमपि भवति, अनन्तरं मोक्षफलमपि अस्माकं भवत्येव। अतः परमपुरुषे हरौ
परमपुरुषे हरौ अस्माभिः विशेषरूपेण भक्तिः करणीया इति उच्यते। अकामस्तर्वकामो वा मोक्षकामो उदारधीः तीव्रेण भक्तियोगेन यदेत पुरुषं परम् इत्येतत् सर्वम् उक्तम्। हरे नमः। श्रीकृष्णार्पणमस्तु। हरे नमः। हरे नमः। ಧನ್ಯವಾದः. हरे नमः।